ध्वनिर्वर्णः पदं वाक्यम् इत्यास्पद चतुष्टयम् यस्याः सूक्ष्मादिभेदेन वाग्देवीं ताम् उपास्महे। करबदर सदृशमखिलं भुवनतलं यत्प्रसादतः कवयः पश्यन्ति सूक्ष्ममतयः सा जयति सरस्वती देवी। सर्वान् उपस्थितान् विदुषः अभिनन्दामि, स्वागतं च व्याहरामि। जानन्त्येव भवन्तः यत् संस्कृत भारत्या समायोजितायां विशिष्ट व्याख्यानमालायां व्याख्यान प्रदानाय भवतां समक्षं समुपस्थितोऽहम्। व्याख्यानस्य विषयः वर्तते शब्दार्थ संबंध स्वरूप विमर्शः। जानन्त्येव इदमपि भवन्तः यद्विश्वस्मिन् जगति शब्दात् अर्थबोधः भवतीति सार्वजनिकोऽनुभवः। न हि सर्वेभ्यः शब्देभ्यः सर्वे अर्थाः प्रतीयन्ते बुध्यन्ते। निश्चितात् शब्दात् निश्चितः अर्थः ज्ञायते। घटादि शब्देन घटाद्यर्थस्यैव प्रतीति भवति, न हि पटाद्यर्थस्य। अतः किं कारणम् एतादृश्याम् अवस्थायां वर्तते इति विचार्यते। भवति शब्दार्थयोः मध्ये कश्चन संबंध विशेषः, तेनैव संबंधेन शब्दात् अर्थ प्रत्ययः भवति। संबंध स्वरूपात् प्राक् कः शब्दः कश्च अर्थः इति अस्माभिः अधुना विचार्यते। महामुनिना पतंजलिना शब्द स्वरूप विषये अथ गौर इत्यत्र कः शब्दः इति व्याख्यानावसरे येनोच्चारितेन सासना लांगूल ककुद खुरविषाणीनां संप्रत्ययो भवति, असौ शब्दः इति अभिहितम्। ततः प्राक् द्रव्याकृति गुण क्रियादीन् निरस्य शब्दस्य लक्षणद्वयं तेन प्रस्तूयते। प्रथमं तावत् येनोच्चारितेन सासना लांगूल ककुद खुरविषाणीनां संप्रत्ययो भवति, असौ शब्दः। अपरं च शब्दलक्षणं तेन प्रस्तुतं प्रतीत पदार्थ को लोके ध्वनिरिति शब्दः। अत्र तावत् प्रथमं यत् शब्दलक्षणं वर्तते येनोच्चारितेन सासना लांगूल ककुद खुरविषाणीनां संप्रत्ययो भवति, असौ शब्दः इति लक्षणं नित्यशब्दम् आलक्ष्य विहितम्। यतः अत्र लक्षणे शब्दः यः प्रयुक्तः स शब्दः
वाक्यस्फोटात्मकः वर्तते। वाक्यस्फोटश्च नित्यः वर्तते। स्फुटति प्रकाशते अर्थः अस्मात् इति स्फोटः भवति। स वाचकः भवति, व्यज्ञः भवति। स्फुट्यते व्यज्यते अनेन असौ अपि स्फोटः भवति। तेन व्यञ्जकस्य व्युत्पत्तिः दर्शिता। अतः प्रथमं लक्षणं स्फोटात्मकं शब्दस्य यद् वर्तते स व्यङ्ग्यः वर्तते। अपरं च लक्षणं प्रतीतपदार्थ को लोके ध्वनिरिति शब्दः इति यत् प्रस्तुतं तत्स्फोटस्य व्यञ्जकः ध्वनिः इत्येतदर्थं वर्तते। स्फोटलक्षणे अथवा नित्यशब्दलक्षणे यह शब्दः प्रयुक्तः वर्तते स शब्दः वाक्यस्फोटस्य प्रत्यायकः वर्तते। तत्र पाणिनेः सूत्रं प्रमाणं भवति स्वं रूपं शब्दस्य शब्दसंज्ञा। स्वं पदम् आत्मीयपरं वर्तते। शब्दस्य आत्मीयः अर्थः भवति। रूपपदं स्वरूपबोधकं वर्तते। अतः अर्थविशिष्टः शब्दः शब्दस्य संज्ञी भवति इत्यर्थः समायाति। तेनापि स्फोटः सिद्ध्यति। अपि च वचो अशब्दसंज्ञायाम् इत्यपि पाणिनेः सूत्रं वर्तते। तत्र अशब्दसंज्ञायां वच धातोः ण्यत् प्रत्यये सति कुत्वरहितं वाच्यम् इति प्रयोगः भवति। अथ च शब्दसंज्ञायां सत्यां वच धातोः कुत्वसहितं वाक्यम् इति प्रयोगः भवति। अनेनापि स्फोटात्मक शब्दस्य लक्षणे प्रामाण्यं वर्तते। स्फोटम् अमन्वानेष्वपि सिद्धान्तेषु वाक्यात्मक शब्दस्यैव ग्रहणं भवति। यथा तर्कसंग्रहे पठ्यते आप्तवाक्यं शब्दः। अतः शब्दग्रहणेन वाक्यात्मक शब्दः अत्र गृह्यते। अपि च स्वयं शब्दोपि आविष्कारार्थक शब्द धातुना व्युत्पद्यते। शब्दते अनेन इति शब्दः शब्दयति इति शब्दः इति व्युत्पत्त्या कर्तरि अच् प्रत्ययेन करणे वा अच् प्रत्ययेन निष्पन्नः शब्दः प्रकाशनं प्रकाशकं च अर्थं प्रस्तौति। अतः स्फुटति प्रकाशते अर्थः अस्मात् इति स्फोटः प्रकाशकं भवति। तथैव शब्दोपि प्रकाशकम् अर्थम् अत्र प्रस्तौति। अनेन सिद्ध्यति यत्र नित्यशब्दलक्षणे येनोच्चारितेन शासना लांगूल ककुर खुरविषाणीनां संप्रत्ययो भवति असौ शब्दः इति शब्दः वाक्यस्फोटात्मकः शब्दः अत्र प्रस्तुतः। द्वितीयो ध्वन्यात्मकः शब्दो कार्यशब्दः विद्यते। पश्वसान्निके आदावेव ध्वनिं शब्दं कुरु मा शब्दं कार्षिः शब्दकारी अयं माणवकः इत्येवं शब्दं कुर्वन् ध्वनिं कुरुते।
तत्र क्री धातोः यः प्रयोगः वर्तते, शब्दं माकार्षि, शब्दं कुरु, शब्दकारी अयं माणवकः इत्यत्र क्री धातोः यः प्रयोगः वर्तते स क्री धातुः उत्पादनार्थकः वर्तते। तेन उत्पादनार्थकत्वेन कार्यता गम्यते, अतः कार्यशब्दस्य इदं लक्षणं वर्तते। अयं शब्दः वैखरी रूपात्मकः। अतश्चोक्तं तपरस्तत्कालस्य इति सूत्रभाष्ये स्फोटः शब्दः, ध्वनिः शब्दगुणः। शब्दगुणः अर्थात शब्दस्य, स्फोटात्मक शब्दस्य उपकारकः। अतः अनेन सिद्ध्यति यत् ध्वन्यात्मकः शब्दः गुणरूपः वर्तते, यह उपकारकः वर्तते। स्फोटात्मकस्तः शब्दः नित्यशब्दः स्फोटरूपः वर्तते, तस्य उपकारः ध्वनिना गुणरूपेण क्रियते, अतः उपकार्योपकारक भाव संबंधः अत्र सिद्ध्यति। महर्षि पाणिनिना सिद्धान्ते शब्दस्य नित्यत्वम् अंगीकृत्य शब्दानां प्रकृतिप्रत्ययादिभिः विभजनं प्रस्तुतं। तेनापि सिद्ध्यति यत् नित्यशब्दस्य सत्वेपि कार्यशब्दस्य विवेचनं शास्त्रादिभिः आवश्यकं वर्तते। इदमेव प्रसादितम् आचार्येण भर्तृहरिणा उपायाः शिक्षमाणानां बालानाम् अपलालनाः असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते। नित्यशब्दस्य सिद्ध्यर्थं कार्यशब्दस्य सिद्धि आवश्यकी वर्तते। यथा बालाः यदा प्रभाषमाणाः भवन्ति तदा आदौ अम्बाम्बेति यदा बालः शिक्षमाणः प्रभाषते, अम्बा अम्बा इत्येवं वक्ति। यः कोऽपि समायाति अम्बा अम्बा इत्येव स वक्ति। तदनन्तरं संस्कारः समुत्पाद्यते, माता माता, पिता पिता इत्येवं ब्रवीति। किन्तु असन्मार्गे समारूढ़े सत्यपि यः कोऽपि समायाति स अम्बाम्बेति इत्येवं ब्रवीति। वयं प्रसन्नाः भवामः यदा तस्य वाणी स्फीता भवति, तस्य वाक् स्फीता भवति, तदा अस्माभिः निरुध्यते नेयम् अम्बा, इयं भगिनी वर्तते, अयं भ्राता वर्तते, अयं पिता वर्तते इत्येवम् अस्माभिः प्रशिक्ष्यते। असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते, सन्मार्गे आरूढ़ः भवति। इत्येवमेव प्रकृतिप्रत्ययादिभिः लोकव्यवहारः। यतः येन शब्देन लोकव्यवहारः जायते कार्यशब्देन, तस्य प्रकृतिप्रत्ययादिभिः विभजनं कृत्वा लोकव्यवहारः क्रियते। लोकव्यवहारार्थं शब्द साधुत्वं विधीयते। तदनन्तरं सिद्धान्ते स्फोटात्मकः शब्दः अवगम्यते। अतः एषः सरणी वर्तते। इत्येवं शब्दस्य स्वरूपं प्रतिपादितं भवति। अर्थस्य स्वरूपं भवति शब्दप्रतिपाद्यः अर्थः भवति। शब्दस्य यः प्रतिपाद्यः भवति स अर्थरूपेण अस्माभिः अवबुध्यते। आचार्येण भर्तृहरिणा वाक्यपदीये सम्यगुक्तं यस्मिंस्तु चरिते शब्दे यदा योऽर्थः प्रतीयते तमाहुरर्थं तस्यैव नान्यदर्थस्य लक्षणम्। तत्रापि अर्थस्य लक्षणे वाक्यार्थस्यैव प्राधान्यं भवति।
वाक्यार्थस्यैव विकल्पात् विकल्पानामपि भावनाश्रयाच्च। भर्तृहरि तत्रैव सम्यक् ब्रवीति अविकल्पेपि वाक्यार्थे विकल्पा भावनाश्रयः। यद्यपि वाक्यार्थ एकः एव भवति, वाक्यस्फोट एक एव भवति, तथापि लोक व्यवहारार्थं वाक्यार्थे भावनाश्रयाः विकल्पाः संभवन्ति। सच वाक्यार्थः प्रतिभात्मकः एव भवति। अतः सर्वोपि शब्दः प्रतिभाया एव हेतु भवति, न केवलं पदात्मको वाक्यात्मको वा अपितु ध्वन्यात्मको वर्णात्मको वा शब्दोपि प्रतिभा हेतु भवति। यथा करतालिका शब्दात् काकाः पलायन्ते, घंटा शब्दाच्च छात्रा अध्यापकाश्च अध्ययनाध्यापने प्रवृत्ता भवन्ति। एवमेव बालानां तिरश्चां जडानां च कृते प्रवृत्त्यादिरूपः शब्द व्यवहारः प्रतिभायां हेतुः स्मृतः। अभ्यासात् प्रतिभा हेतुः शब्दः सर्वोपरि स्मृतः। बालानां च तिरश्चां च यथार्थ प्रतिपादने इति भर्तृहरिणा प्रतिपादितम्। अत्र अभ्यासात् इत्यस्य अनादिवासनावशात् इत्यर्थः समायाति। सा चेयं प्रतिभा स्फुटात्मिकैव तत्त्वतः शब्दार्थैक्य प्रतिपादिका भवति। अतश्च नियतशब्दैः नियतार्थाः अवबुध्यन्ते। इयमेव शब्दार्थ संबंधानां नित्यत्व प्रतिपादिका भवति। पदसमूहो वाक्यम् अर्थसमाप्तौ इति न्यायभाष्यकारस्य वात्स्यायनस्य प्रयोगः अपि वाक्यार्थस्य प्राधान्यं संपुष्णाति। इत्थम् अर्थस्य सामान्यं विवेचनं मया प्रस्तुतम्। अधुना सम्बन्धस्य स्वरूपं कीदृशम् इत्येदपि विचार्यते। सम्बन्धस्य विषये संबध्नाति इति सम्बन्धः। संबंध विषये वैयाकरणैः प्रायेण अन्यैश्च दार्शनिकैः व्यवहारे च संबंधस्य द्विष्ठत्वं स्वीक्रियते। तस्य लक्षणं क्रियते मंजूषादौ संबंधिद्वय भिन्नत्वे सति दिष्ठत्वे च सति आश्रयतया विशिष्ट बुद्धि नियामकत्वं संबंधत्वम्। अनेन संयोगः समवायः एतयोः संबंधत्वं समायाति। किंतु यदा अस्माभिः करतलं करयोः तलौ संयुज्य प्रणम्यते तदा तत्र आश्रयतया विशिष्ट बुद्धिनियामकत्वं न संगच्छते। किंतु तत्रापि संबंधस्तु वर्तते एव। अतः न्यायनये न्यायशास्त्रे अन्यदपि परिष्कृतं संबंधलक्षणं प्रस्तुतं वर्तते। तच्च संबंधस्य लक्षणं वर्तते प्रकार विशेष भिन्नत्वे सति अथवा विशेष विशेषण भिन्नत्वे सति विशिष्ट बुद्धि विषयत्वं संबंधत्वं। तेन वृत्ति नियामक न केवलं वृत्ति नियामकस्यैव संबंधत्वं अपितु वृत्ति नियामक तादात्म्यादेरपि संबंधत्वं निराबाधं भवति।
तत्र भूतलघटयोरिव संयोगः सम्बन्धः भवति। एतादृशः सम्बन्धः वृत्तिनियामकः सम्बन्धः वर्तते। समवायोपि वृत्तिनियामकः सम्बन्धः वर्तते। व्याप्तिसम्बन्धोपि वृत्तिनियामकः सम्बन्धः वर्तते। अन्ये सम्बन्धाः विषयविषयभावादिसम्बन्धाः तादात्म्यादिसम्बन्धाः वृत्तिनियामकसम्बन्धाः भवन्ति। प्रकृते विचारयामः यत् शब्दार्थयोः मध्ये कः सम्बन्धः। तत्र प्रथमं तावत् संयोगसम्बन्धः विचार्यते। संयोगः कुत्र भवति वयं जानीमः। अप्राप्तयोस्तु या प्राप्तिः सैव संयोग ईरितः। ययोः द्रव्ययोः अप्राप्तिः भवति, किन्तु येन प्राप्तिः अप्राप्तयोः प्राप्तिः भवति सः सम्बन्धः संयोगः भवति। पुस्तकम् अन्यत्र वर्तते, काष्ठम् आसन्दिका वा अन्यत्र वर्तते, ततः पुस्तकम् आनीय आसन्दिकायां व्यवस्थाप्यते। अप्राप्तयोः तत्र प्राप्तिः भवति, अतः स संयोगः सम्बन्धः भवति। अयं च सम्बन्धः अनित्यः भवति। अपि च संयोगः सम्बन्धः द्रव्ययोरेव भवति। द्रव्यगुणयोः समवायः सम्बन्धः भवति, तत्र संयोगः सम्बन्धः न भवति। संयोगसम्बन्धे सति दूरस्थस्य कस्यापि पदार्थस्य केनापि पदार्थेन सह समीपता बोध्यते, तदैव सामीप्ये सत्येव संयोगसम्बन्धः सम्भवति। अस्माकं यः प्रसङ्गः वर्तते शब्दार्थयोः मध्ये संयोगः सम्बन्धः भवितुम् अर्हति न वा, अत्र संयोगः सम्बन्धः भवितुं नार्हति। तत्र को हेतुः? यतः अप्राप्तयोः प्राप्तिः न भवति। शब्दे अर्थः भवत्येव, शब्दनिष्ठः अर्थः वर्तते एव, अप्राप्तयोः प्राप्तिः न भवति। अस्तु, अर्थशब्दः पदार्थपरकः। अस्माभिः उच्यते पुस्तकम् आनीयताम्, तर्हि पुस्तक शब्दस्य उच्चारणं क्रियते, आनयनं पुस्तक पदार्थस्य भवति, किन्तु आनयनं दूरस्थस्य पुस्तकस्य आनयनं शब्दस्य अन्तिके न भवति। यतः पुस्तकं शब्दस्य अन्तिके न आनीयते, अथवा शब्दस्य प्रयोगः यदा भवति सः शब्दः पदार्थसमीपे न गच्छति, अतः संयोगः सम्बन्धः तत्र भवितुं नार्हति। द्वितीयं च कारणं द्रव्ययोरेव संयोगः भवति। शब्दः गुणः भवति, अर्थोपि गुणः भवितुं शक्यते। यद्यपि द्रव्यमपि भवति, किन्तु गुणोपि भवितुं शक्यते। ये पदार्थाः परिगण्यन्ते तत्र पदार्थेषु गुणोपि भवति, अतः शब्दोपि गुणः भवति, अर्थोपि गुणः भवति। गुणेषु गुणाः न वर्तन्ते इति नियमात् तत्र शब्दार्थयोः मध्ये संयोगसम्बन्धः भवितुं नार्हति। अतः संयोगसम्बन्धाभावे सति यदि समवायसम्बन्धोपरि चर्चा क्रियते सोपि नैव भवितुम् अर्हति। यतः समवायः नित्यः सम्बन्धः भवति। यत्र यत्र धूमः तत्र तत्र वह्निः भवति, अथवा गुणगुणिनोः समवायः भवति।
तर्हि गुणगुणिनोः समवायः भवति, गुणगुणयोः समवायस्तु न भवति, गुणद्रव्ययोरेव समवायः भवति। शब्दः अर्थः उभावपि गुणौ भवितुं शक्नुतः, अतः तत्र समवायसम्बन्धोऽपि न प्रवर्तते। समवायसम्बन्धः यथा समवायसम्बन्धः न प्रवर्तते तथैव व्याप्तिसम्बन्धोऽपि नैव अत्र भवितुं शक्यते। यत्र यत्र धूमस्तत्र वह्निः इत्यादि रूपेण व्याप्तिः भवति। यत्र शब्दः तत्र अर्थः इत्यादि व्याप्तिः शब्दार्थयोः न भवति। यतः शब्दः मुखे वर्तते, अर्थः मुखात् बहिः अन्यत्र स्थितो भवति, पदार्थः अन्यत्र स्थितो भवति। अतः यत्र शब्दः तत्र अर्थः, एतादृशी व्याप्तिरपि नैव भवितुं शक्यते। तादात्म्यमपि सम्बन्धो न भवति। यदि तादात्म्यं सम्बन्धः स्यात् तदा वन्यशब्दोच्चारणे सति शब्दस्य यः अर्थः भवति, वन्यरूप पदार्थः भवति, तस्य अन्तिकता भवेत्। अन्तिके सति मुखदाह भवेत्। अतः मुखदाहादि समस्या निराकरणार्थं तादात्म्यादेरपि सम्बन्धत्वम् अत्र नैव अङ्गीकर्तुं शक्यते। तर्हि कः सम्बन्धः शब्दार्थयोर्मध्ये भवति इति विचार्यते। स सम्बन्धः वृत्तिनाम्ना व्यवह्रियते। वृत्तिशब्दस्य व्युत्पत्तिः वर्तते शब्दे अर्थो अनया इति करणे तिन् प्रत्ययः भवति, अथवा शब्दार्थयोः वर्तते, असौ अपि वृत्तिशब्दः प्रयुज्यते, बाहुल्कात् कर्तरि अपि तिन् प्रत्ययः भवितुं शक्यते। अतः स वृत्तिसम्बन्धः कीदृशः भवति? पदपदार्थयोः मध्ये यः सम्बन्धः भवति स वृत्तिनामकः सम्बन्धः भवति। स एव वृत्तिसम्बन्धः सावद्बोध जनने प्रयुज्यते। तस्मात् वृत्तिनामकः सम्बन्धः परिभाषितः वर्तते सम्यग् रूपेण न्यायादिग्रन्थेषु। गङ्गेशोपाध्यायेन तत्त्वचिन्तामणौ संकेतितं सावद्बोधोपैकः सम्बन्धः वृत्तिः। सावद्बोध जनिकाया पदार्थोपस्थितिः, तस्या उपस्थितिर्जनकं यस्य पदपदार्थयोः सम्बन्धविशेषस्य ज्ञानं, तज्ज्ञानविषयसम्बन्ध एव पदपदार्थयोः मध्ये वृत्त्याख्यसम्बन्धः उच्यते। सा च वृत्तिः त्रिधा प्रायेण मन्यते, शक्तिर्लक्षणा व्यञ्जना चेति रूपेण। न्यायनये संकेतो लक्षणाचार्थे पदवृत्तिः इत्यनेन गदाधर भट्टाचार्यः शक्तिवादे प्रारंभं करोति। तत् संकेतो लक्षणाचार्थे पदवृत्तिः। पदवृत्तिः द्विधा तेन वर्णिता, संकेतरूपा पदवृत्तिः, लक्षणारूपा च पदवृत्तिः। व्यञ्जनानैयायिकैः नाङ्गीक्रियते। संकेत एव शक्तिः वर्तते। स च संकेतः द्विधा भवति। ऐश्वर्यः संकेतः भवति, अथ च आधुनिकोऽपि संकेतः भवति। ऐश्वर्यः संकेतः, ईश्वरकृतः संकेतः ऐश्वर्यः संकेतः भवति। अस्मात् शब्दात् अयम् अर्थो बोद्धव्यः। अर्थविशेषकः पदप्रकारकः सम्बन्धः। एकः एका ईश्वरेच्छा वर्तते, अपरा च ईश्वरेच्छा भवति। एतत् पदम् इमम् अर्थं बोधयतु
पदविशेषकम, पदविशेषक अर्थ प्रकारिका इच्छा, अपरा इच्छा वर्तते ईश्वरस्य। अतः ईश्वर संकेत द्विधा, ईश्वरेच्छा द्विधा भवति। एषा ईश्वरेच्छा नित्या भवति, अतः ऐश्वर्यः संकेत नित्यः भवति। सच संकेतः वेदादौ अस्माभिः अवगम्यते। वेदस्य न्यायमते वेदस्य कर्ता ईश्वरः मन्यते, ईश्वरेच्छा तत्र वर्तते। ईश्वरेच्छा प्रयुक्तः वेदशास्त्रं वर्तते, स वेदः नित्यः वर्तते, अतः सा ईश्वरेच्छा नित्या वर्तते। अपरः संकेतः भवति आधुनिकः संकेतः। यथा पाणिन्यादिमुनिभिः नदीवृद्ध्यादि संज्ञा विधीयते, अस्माभिश्च नवनवाः प्रयोगाः, नवनवानि नामानि वा विधीयन्ते। स्कूटर, मोटर इत्यादि नामानि अस्माभिः प्रयुज्यन्ते। एषा आधुनिकेच्छा वर्तते, आधुनिक संकेतः वर्तते। ईदृशः शब्दः पारिभाषिकः शब्दः कथयितुं शक्यते। ऐश्वर्यः संकेतः वाचकः भवति। अयमेव वाचक पारिभाषिकयोर्मध्ये भेदः भवति। अतः पदवाक्य रत्नाकरे महामहोपाध्यायेन गोकुलनाथेन उक्तम् एतद्विषये, संकेतो द्विविधो नित्यो जन्य इत्यादिमो भिदः, अपरः परिभाषातौ अविशेषेण बोधकौ। एकः वाचकः, अपरः पारिभाषिकः शब्दः भवति। अनेन संकेतेन ईश्वरेच्छात्मकेन यः सम्बन्धोऽपि वर्तते, संकेत एव सम्बन्धः तत्र वर्तते। अनेन दर्शितं यत् मीमांसकानां मते यह स्वाभाविकी शक्ति ही अंगीक्रियते, यह स्वाभाविकः सम्बन्धः अंगीक्रियते, स निराक्रियते। अपितु समयकृतः संकेतकृतः अयं सम्बन्धः वर्तते, ईश्वरकृतः ईश्वरेच्छात्मकः अयं सम्बन्धः वर्तते, पुरुषविशेषेण विहितः अयं संकेतः वर्तते, न तो स्वाभाविक औत्पत्तिकः संकेतः न वर्तते। तर्हि मीमांसकानां दृष्ट्या शब्दार्थ संबंधः कीदृशः इत्यपि प्रासंगिकः वर्तते। मीमांसक जैमिनीय सूत्रं वर्तते, औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धस्तस्य ज्ञानम् उपदेशो अव्यतिरेकश्चार्थे अनुपलब्धे तत्प्रमाणे बादरायणस्य अनपेक्षत्वात् इति जैमिनीयं सूत्रं वर्तते। तत्र औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः, शब्दस्य अर्थेन सम्बन्धः कीदृशः औत्पत्तिकः सम्बन्धः भवति। औत्पत्तिकः अर्थात् उत्पत्त्या विहितः। उत्पत्ति शब्दः स्वभावपरः, लक्षणया उत्पत्ति शब्दः अत्र स्वभावपरः वर्तते। औत्पत्तिकः इत्यस्य आशयः वर्तते, अर्थः वर्तते स्वाभाविकः, अर्थात् शब्दस्य साहचर्येणैव अर्थोऽपि समायाति। तयोर्मध्ये स्वाभाविकः सम्बन्धः वर्तते, न तु शब्दानन्तरं पश्चात्कालिकः अयं सम्बन्धः वर्तते, स्वाभाविकः सम्बन्धः वर्तते। अतः अयमपि नित्यः सम्बन्धः वर्तते। शब्द अर्थयोरपि नित्यता येषां मते समायाति। अयं सम्बन्धः मीमांसकानां मते संज्ञारूपेण प्रत्यायक भावरूपेण अपि अभिधीयते। स च सम्बन्धः अनादिः सम्बन्धः भवति। अयमेव वाच्यवाचक पदेनापि मीमांसकैः व्यवह्रियते। एषा सरणिः वर्तते मीमांसकानां।
तर्हि वैयाकरणानां कीदृशी सरणी भवति? वैयाकरण मते सर्वतः प्राक् विचार्यते यत् मुनित्रयस्य मते शब्द संबंधस्य किं स्वरूपम्। एतद् विचारणे सति इदं प्रतीयते यत् पतंजलि पाणिनि कात्यायन पतंजलि मुनीनां मते संबंधस्य कीदृशं स्वरूपं वर्तते इति निश्चित रूपेण कथयितुं न पार्यते। यतः विनिश्चायकः कोऽपि लेखः स्पष्टोल्लेखः मुनित्रयेण नैव विहितः वर्तते। अस्माभिः इदम् आशंकितुं शक्यते यत् तदशिष्यं संज्ञाप्रमाणत्वात् सिद्धे शब्दार्थ संबंधे नित्यो यर्थवताम् अर्थैरभिसंबन्धः इत्यादि वचनानि पाणिनि कात्यायन पतंजलिनां यानि सन्ति तानि किं शब्दार्थयोः मध्ये संबंधस्य विनिश्चायकानि न सन्ति? मया प्रोच्यते यत् एतानि यानि वचनानि सन्ति तानि सर्वाणि शब्दार्थयोः मध्ये शब्दार्थ संबंधानां नित्यत्व प्रतिपादकानि वचनानि वर्तन्ते, न तो शब्दार्थयोः मध्ये संबंधस्य स्वरूपावबोधकानि एतानि वचनानि सन्ति। तर्हि किं तेषां मते संबंधस्य स्वरूपं निर्धारयितुं न शक्यते? शक्यते, विचारणा कर्तुं शक्यते। तर्हि कथं न विचारितम् इत्यत्र नैव आश्चर्यकरं, यतः वैयाकरणानां शब्दव्युत्पादनं प्रमुखं लक्ष्यं वर्तते। पदार्थव्युत्पादनं लक्षणादिव्युत्पादनं तेषां लक्ष्यं न वर्तते। यत्र क्वचित् लक्षणं तैः प्रस्तूयते तत् क्वचित् की प्रवृत्तिः भवति, यतः एषा शास्त्रसरणी भवति। यथा वैशेषिकानां लक्ष्यं पदार्थ लक्षण प्रतिपादनं वर्तते, पद शब्दादि व्युत्पत्ति प्रतिपादनं तेषां लक्ष्यं न वर्तते, किंतु क्वचित् की व्युत्पत्तिः तैरपि प्रदर्श्यते। अतः क्वचित् कः प्रयोगः भवति लक्षण विधानस्य लक्षण प्रस्तुतीकरणे क्वचित् की प्रवृत्ति भवति, तत्र प्रासंगिकी न वर्तते एषा प्रवृत्तिः। अतः तैः नैव तत्र प्रस्तुतं लक्षणं सम्बन्धस्य, किन्तु सम्बन्धस्य किं स्वरूपं भवितुम् अर्हति अस्माभिः विचारयितुं शक्यते। कथं? यत् वेदस्य मुखरूपेण व्याकरणस्य वर्णनं वर्तते। मुखमिव मुख्यं भवति। षडङ्गेषु व्याकरणस्य मुख्यता वर्तते, प्राधान्यं वर्तते। षडङ्गेषु व्याकरणं प्रधानं भवति। अतः मीमांसकानां यत् सम्बन्धविषये स्वरूपं वर्तते तदेव स्वरूपं मुनित्रयस्य मते भी भवितुं शक्नोति। अत्र प्रमाणं वर्तते महाभाष्यकृता पतंजलिना महामुनिना चत्वारि शृंगा त्रयोस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधाबद्धो वृषभो रोरवीति महो देवो मर्त्यान् आविवेश इति वेदमन्त्रं पतंजलिना वेदमन्त्रः समुद्धृतः। अनेन च वेदमन्त्रेण पतंजलिना ब्रह्मदर्शने एव स्वाभिप्रायः आविष्कृतः। अतः मीमांसकानां मते यस्वाभाविकः सम्बन्धः भवति स स्वाभाविकः सम्बन्धः मुनित्रयस्य मतेपि
भवितुं शक्यते इति एषा विचारणा वर्तते। अस्तु तर्हि स्पष्टरूपेण सम्बन्धस्य व्याकरणनये स्वरूपं कुत्र प्रतिपादितं वर्तते? आचार्येण भर्तृहरिणा संबंधस्य स्वरूप विषय प्रोक्तं वर्तते। ज्ञानं प्रयोक्तुर्बाह्योऽर्थः स्वरूपं च प्रतीयते, शब्दैरुच्चरितैस्तेषां सम्बन्धः समवस्थितः। तैः तेन अनया कारिकया भर्तृहरिणा संबंधः द्विविधः सम्पादितः। कार्यकारण भावरूपः सम्बन्धः, योग्यतारूपस्य सम्बन्धः तेन प्रतिपादितः। योग्यतारूपः सम्बन्धः वाच्यवाचक भावात्मकः एव तेन प्रतिपादितः। अतः वाच्यवाचक भाव संबंधः अथवा योग्यता संबंधः अथ च कार्यकारण भाव संबंधः, द्वयोः सम्बन्धयोः तेन प्रतिपादनं विहितं वर्तते। इतोपि स्पष्टरूपेण भट्टनागेशेन पदपदार्थयोः मध्ये सम्बन्धविषये प्रोक्तं यत् पदपदार्थयोः सम्बन्धान्तरमेव शक्तिः वाच्यवाचक भावापर पर्यायः। वाच्यवाचक भावात्मिका शक्ति ही तेन प्रोक्ता। सैव शक्ति ही भट्टनागेशेन संबंध रूपेणापि प्रोक्तम। पदपदार्थयोः संबंधांतरमेव शक्ति। संबंधांतरम अर्थात पदार्थांतरम। अखंडः पदार्थांतरः तेन मन्यते। अखंडोपाधि रूपेण स मनुते। अत्र एषा भ्रांति अस्माभिः नैव पालनीया यत् नागेशेन तादात्म्य संबंध अंगीक्रियते। मंजूषादौ प्रायेण तादात्म्यस्य वर्णनं तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वं तादात्म्यम् इति तेन प्रतिपादितं वर्तते। किंतु महाभाष्यस्य प्रदीपोद्योत टीकायां तेन स्पष्टीकृतं वर्तते यत् तादात्म्यम् अस्माकं मते सम्बन्धः नास्ति। यत्र क्वचन अस्माकं तादात्म्यस्य प्रतिपादनं विहितं वर्तते, बाहुल्येन यत्र क्वचन तादात्म्यं प्रतिपादितं वर्तते, तत्तु भर्तृहरिणा यत् प्रतिपादितं तन्मतम् अनुसृत्यैव अस्माभिः प्रतिपादितं। नैव अस्माकं तादात्म्य संबंधस्य शब्दार्थयोर्मध्ये प्रतिपादनं वर्तते। स अग्रे ब्रवीति यत् तादात्म्यं तु शक्तेः ग्राहकं वर्तते। शक्तिग्राहकं तादात्म्यं वर्तते। तच्च तादात्म्यं न तो शक्तिरूपं वर्तते, तच्च तादात्म्यं भेदाभेदघटितं वर्तते। भेदः वास्तवः वर्तते, अभेदस्तु आध्यासिकः वर्तते, आरोपितः वर्तते। भेदः वास्तवः वर्तते, अतः तस्य वाचकः प्रणवः इति तस्य उदाहरणं भवति। अभेदः अवास्तविकः वर्तते, अतः ओम इत्येकाक्षरं ब्रह्म रामेति द्व्यक्षरं नाम मानभंग पिनाकिनः इति तस्य उदाहरणं भवितुं शक्नोति। इत्येवं रूपेण आचार्यः नागेशभट्टः सम्बन्धविषये प्रतिपादयति। सांख्यदर्शनेपि यैव शब्दार्थशक्तिः सैव सम्बन्धः प्रतिपाद्यते। अतश्चोक्तं सांख्यसूत्रे वाच्यवाचक भावः सम्बन्धः शब्दार्थयोः, अतः सांकेतिकी शक्तिः सांख्यदर्शने स्वीक्रियते। आलंकारिकाणां साहित्यकानां मते मुख्यार्थबोधकः शब्दव्यापारो विधा उच्यते।
सा च अभिधा संकेतात्मिकैव भवति, साक्षात् संकेतितो मुख्योऽर्थः, तत्र व्यापारो अस्य अभिधा इति मम्मटोक्तिः अस्माभिः पठ्यते। अतः संकेतात्मिकैव तत्र अभिधा शक्तिः स एव सम्बन्धः साहित्यिकैरपि अङ्गीक्रियते। इत्थं संक्षेपेण नैयायिकानां मते, वैयाकरणानां मते, दार्शनिकेषु मीमांसकानां मते, पूर्वमीमांसा उत्तरमीमांसयोः यः यद् मतं वर्तते तद् अस्माभिः अत्र प्रतिपादितं। सांख्यदर्शनस्य साहित्यक आलङ्कारिकस्य च मतम् अस्माभिः संक्षेपेण प्रतिपादितं वर्तते। निष्कर्षरूपेण अस्माभिः कथयितुं शक्यते यत् पूर्वमीमांसा उत्तरमीमांसयोः शब्दार्थयोः सम्बन्धः पदार्थान्तररूपः अनादिरेव शक्त्याख्यः अभ्युपगतः। यथा यह शब्दशास्त्रे सर्वैः ऐकमत्येन अभ्युपेयते पदार्थान्तररूपः। स च शब्दार्थसम्बन्धः शक्तिनाम्ना अभिधानाम्ना वाच्यवाचक भावपदेन प्रत्यायक भावपदेन च व्यपदिश्यते मीमांसकैः। नैयायिकाभ्युपगतः संकेतशक्तिपक्षोऽपि सामञ्जस्योन्मुखीदृष्ट्या विचारे क्रियमाणे सति अनादिशब्दार्थसम्बन्धतो नैव सर्वथा प्रतिकूलः। यतः शब्दार्थसम्बन्धस्य ईश्वरेच्छात्मकत्वेऽपि ईश्वरम् आदाय अनादित्वस्य क्षतिर्न भवति। ईश्वरानादित्वप्रयुक्तस्य ईश्वरेच्छात्मकसंकेतेऽपि अनादित्वोपचार संभवः नैयायिकानां मतेऽपि भवितुं शक्यते। ईश्वरम् अमन्वानेनापि नैयायिकोक्त संकेते ईश्वरीयत्व विशेषणम् अनादित्वार्थकतया समन्वयितुं शक्यम्। संबध्नातीति सम्बन्धः इति व्युत्पत्ति भवति। अनया व्युत्पत्त्या द्वौ प्रकार विशेष्यौ यथा संयोगो समवायो वा संबध्नीतः तथा इच्छापि पदपदार्थौ संबध्नात्येव। द्वयोश्च संबंधनात्मकः संबंधो न केवलं वृत्तिता नियामकः एव अपितु वृत्त्यनियामकोऽपि भवितुं शक्यते। वृत्त्यनियामकतादात्म्यादेरपि शास्त्रेषु बहुशः संबंधतया व्यवहृतत्वात् अतो विशेषविशेषणभिन्नत्वे सति प्रकारविशेषभिन्नत्वे सति विशिष्टबुद्धिनियामकत्वं सम्बन्धत्वं भवति। एतदपि सम्बन्धलक्षणं नैयायिकानां समीचीनं भवति इति निष्कर्षः भवति। अनया रीत्या अस्माभिः प्रतिपादितुं शक्यते यत् अनादित्वं यथा मीमांसकैः अङ्गीक्रियते, वैयाकरणैः अङ्गीक्रियते, नित्यत्वम् अपि अङ्गीक्रियते, तथैव ईश्वरेच्छात्मकरूपेण ईश्वरेच्छा प्रयुक्तत्वेन ईश्वरस्य अनादित्वं ईश्वरेच्छायाः नित्यत्वं च अत्र समायात्येव। अतः यथा कथञ्चित् समेषां दार्शनिकानां समन्वयोऽपि कर्तुं शक्यते इत्येव संक्षेपेण उक्त्वा मया विरम्यते। कीदृशः प्रसंगः मया उपस्थापितः इति विद्वांसैः एव प्रमाणं। मया तु यादृशी यथामति यादृशी मतिः मया धार्यते तादृशी विवेचना अत्र विहिता। यत्र क्वचन त्रुटयः ताः त्रुटयः भवद्भिः क्षम्यन्तां। धन्यवादाः।